श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं त्रिचत्वारिंशः सर्गः। युध्यतां तु ततस्तेषां वानराणां महात्मनां राक्षसां सम्बभूवात बलरोषस्तु दारुणः। देहयैः काञ्चनापीडैः गजैश्चाग्नि शिकोपमैः रथैश्चादित्यसङ्काशैः कवचैश्च मनोरमैः निर्ययूराक्षसा वीरा नादयन्तो दिशो दश। राक्षसा भीमकर्मणो भीमकर्माणो रावणस्य जयेषिणः। राक्षसा भीमकर्माणो रावणस्य जयेषिणः। वानराणपि वानराणामपि चमूर्बृहति जयामिच्छताम् जयमिच्छताम् वानराणामपि चमूर्बृहति च जयमिच्छताम् अभ्यदावततां सेनां राक्षसां घोरकर्मणाम्। एतस्मिन्नन्तरे तेषाम् अन्योन्य अभिधावतां राक्षसां वानराणां च द्वन्द्वयुद्धमवर्तत। अङ्गदेन इन्द्रजित् सार्धं बालियुत्पुत्रेण राक्षसः आयुध्यत महातेजम् आयुध्यत महातेजम् व्युम्बकेन यथान्धकः। प्रजङ्गेन च सम्पातिर्नित्यं दुर्दर्शनो रणे जम्बुमालिनमारब्धो हनुमानपि वानरः। सङ्गतस्तु महाक्रोधो राक्षसो रावणानुजः। समरे तीक्ष्णवेगेन शत्रुघ्नेन विभीषणः तपनेन गजः सार्धं राक्षसेन महाबलः। निकुम्भेन महातेज नीलोऽपि समयुध्यत। वानरेन्द्रस्तु सुग्रीवः प्रगसेन सुसङ्गतः। सङ्गतः समरे श्रीमान् विरूपाक्षेण लक्ष्मणः। अग्निकेतुः सुदुर्दर्शो रश्मिकेतुश्च राक्षसः। मित्रघ्नो यज्ञकोपश्च रामेण सह सङ्गताः। वज्रमुष्टिश्च मैन्देन द्विविधेन निप्रभः। राक्षसाभ्यां सुघोराभ्यां कपिमुख्यौ समागतौ वीरप्रतपनो घोरो राक्षसौ रणदुर्धरः वीरः प्रतपनो घोरो राक्षसो रणदुर्धरः। समरे तीक्ष्णवेगेन नलेन समयुध्यत। धर्मस्य पुत्रो बलवान् सुषेण इति विश्रुतः। स विद्युन्मालिना सार्धम् अयुध्यत महाकपिः। वानराश्चापरे घोरा राक्षसैरपरैः सह द्वन्द्वं समीयुः सहसा युद्ध्वाच बहुभिः सह। तत्रासीत् सुमहद्रु युद्धं तुमुलं रोमहर्षणं। राक्षसां वानराणां च वीराणां जयमिच्छताम्। हरिराक्षसदेहेभ्यः प्रसृता केशशार्दूलाः शरीरसङ्घाटवः प्रसुसुः क्षोणितापगाः। आजगानेन्द्रजित् क्रुद्धो वज्रेणेव शतक्रतुः। अङ्गदं गदयो वीरं शत्रुसैन्यविदारणम्। तस्य काञ्चन चित्राङ्गं रथं साश्वं समारतिम् तस्य काञ्चन चित्राङ्गं रथं साश्वं ससारथिम्।
जगान गदया श्रीमान अंगदो वेगवान हरिहि संपातिस्तु प्रजंगेन त्रिभिर्बाणैः समाहतः निजगानाश्वकर्णेन प्रजंगं रणमूर्धनि जम्बुमालीरतस्तस्तु रथशक्त्यां महाबलः बिभेदसमरे क्रुद्धो हनुमन्तं रतनान्तरे हनुमन्तं स्तनान्तरे बिभेदसमरे क्रुद्धो हनुमन्तं स्तनान्तरे तस्य तं रथमास्थाय हनुमान् मारुतात्मजः प्रममाततलेनाशु सह तेनैव रक्षसा नदन् प्रतपनो घोरो नलं सोऽभ्यनुदावत नलः प्रतपनस्याशु पातयामास चक्षुषी भिन्नगात्रशरैस्तीक्ष्णै क्षिप्रहस्तेन रक्षसा ग्रसन्तमिव सैन्यानि प्रगसं वानराधिपः सुग्रीवसप्तपर्णेन निजगानजवेन च प्रपीड्य शरवर्षेण राक्षसं भीमदर्शनम् निजगानविरूपाक्षं शरेणैकेन लक्ष्मणः अग्निकेतुश्च दुर्दर्शो रश्मिकेतुश्च राक्षसः मित्रघ्नो यज्ञकोपश्च राममादीपयच्छरैः तेषां चतुर्णां रामस्तु शिरांसि समरे शरैः क्रुद्धक्ष चतुर्भिश्चिच्छेद घोरैरग्निशिकोम शिकोपमैः वज्रमुष्टिस्तु मैन्देन मुष्टिना निहतोरणे पपात सरत साश्वः सुराट इव भूतले निकुम्भस्तुरणे नीलं नीलाञ्जन चय प्रभं निर्बिभेदशरैस्तै तीक्ष्णैः करैर्मेघमिवांशुभाम् इवांशुमान् पुनः शरशतेनाथ क्षिप्रहस्तो निशाचरः बिभेद समरे नीलं निकुम्भः प्रजहास च तस्यैव रथचक्रेण नीलो विष्णुरिवाहवे शिरश्चिच्छेदसमरे निकुम्भस्य च सारथेः वज्रशनिसमस्पर्शो द्विविधश्च समप्रभम् जगानगिरिशृङ्गेण मिषतां सर्वरक्षसां द्विविधं वानरेन्द्रं तं द्रुमयोदिन माहवे शरैरशनि सङ्काशै स दिव्यादाश निप्रभः स शरैरभिद्वा विद्धाङ्गे द्विविध क्रोधमूर्छितः सालेन सरतं साश्वं निजवानाशनिप्रभम् विद्युन्मालीरतस्तस्तु शरैकाञ्चनभूषणैः सुषेणं ताडयामास ननाद च मुहुर्मुहुः तं रतस्तमतो दृष्ट्वा सुषेणो वानरोत्तमः गिरिशृङ्गेण महता रथमाशून्यपातयत् लाघवेन तु संयुक्तो विद्युन्मालीनिशाचरः अपक्रम्य रथातूर्णं गतापानिशितौ क्षितौ स्थितः ततः क्रोधसमाविष्टः सुषेणो हरिपुङ्गवः शिलां सुमहतीं गृह्य निशाचरमभिद्वत् अभिद्रवत् तमापतन्तं गदया विद्युन्मालीनिशाचरः वक्षस्यभिजगानाशु सुषेणं हरिपुङ्गवम् गदाप्रहारं तं गोस्मच्चिन्त्य प्लवगोतमः तां तूष्णीं पातयामास तस्योरसि महामृदे
शिला प्रहार बिहतो विद्युन्माली निशाचरः निष्पष्ट हृदयो भूमौ गतासुर निपपातः एवं तैव तैर्वानरै शूरै शूरास्ते रजनीचराः द्वन्द्वे विमतितास्तत्र दैत्या इव दिवौकसैः बल्लेश्चान्यैर्गताभिश्च शक्तितोमरसायकैः अपविद्धैश्चापि रथैस्तथा साङ्ग्रामिकैर्हयैः निहतैः कुञ्जरैर्मित्तैः तथा वानरराक्षसैः चक्राक्षयुगदण्डैश्च भग्नैर्धरणि संश्रितैः बभूवायोधनं घोरं गोमायुरणसे सेवितं कबन्धानि समुत्पेतुर्दिक्षु वानररक्षसां विमर्दे तुमुले तस्मिन् देवासुररणोपमे निहन्यमाना हरिपुङ्गा निशाचरा शोणितगन्धमूर्छिताः पुनः सुयुद्धं तरसा समाश्रिता दिवाकरस्यास्तममाभिकाङ्क्षिणः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे त्रिचत्वारिंशः सर्गः।